जनकस्य सुतां देवीं भूमिजातां मनोरमा रामपत्नी नमस्यामि सीतां कमललोचना महालक्ष्मी स्वरूपां तां विष्णोर्वक्षस्थलस्थितां वन्दे विदेहराजस्य तनयां मङ्गलप्रदां शरत्चन्द्रनिभास्यां तां सर्वालङ्कारशोभितां दयासागरसम्भूतां ध्यायामि जनकात्मजाम् अनन्यराघवेणासौ भास्करेण प्रभायथा पातु मां सर्वदा देवी विष्णोर्लोकैकमात्रका दण्डकारण्यवासेया रामस्यानुगता सती पातिव्रत्यतपोनिष्ठा वन्दे तस्याः पदाम्बुजम् अशोकवनमध्यस्था राक्षसीभिः परिवृता रामनामजपासक्ता पातु मां शोकनाशिनी हनुमद्दत्तसन्देशा चूडामणि प्रदायिनी भक्तानुग्रहकामिन्यै सीतायै मङ्गलं सदा अग्निमध्ये प्रविष्टाय शुद्धस्वर्णसमप्रभा लोकशिक्षणहेतवे सीतां तां प्रणमाम्यहम् अयोध्यानगरे रम्ये रामवामाङ्कसंस्थिता राज्यलक्ष्मी स्वरूपां तां भजे सर्वार्थसिद्धये न कश्चिन्नापराधः